लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ वैमात्रेयाय नमः। ॐ गणाध्यक्षाय नमः। ॐ भालचन्द्राय नमः। ॐ वक्रतुण्डाय नमः। ॐ हेरम्बाय नमः। ॐ गजाननाय नमः। ॐ स्कन्दपूर्वजाय नमः। ॐ श्रीमन्महागणाधिपतये नमः। पुष्पैः पूजयामि, धूपम् आघ्रापयामि। वनस्पत्युद्भवैर्दिव्यैः नानागन्धैः सुसंयुतः आग्रेजः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। ॐ श्रीमन्महागणाधिपतये नमः। धूपमाघ्रापयामि, प्रत्यक्षदीपं दर्शयामि। प्रत्यक्षदीपं दर्शयामि। ॐ मानो हि पुंसेज्जातवेद कामस्त्वं पुरुषं जगत् अबिभ्रदग्न आगहि श्रियामा परिपातय। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। ॐ श्रीमन्महागणाधिपतये नमः। फलं निवेदयामि। काश्मीरफलं निवेदयामि। ॐ प्रोक्ष्य अमृते कृत्य ॐ देवस्य त्वादविदुः प्रसवे स्मनो बाहुभ्यां पूष्णोस्ताभ्यामाददेवो। ॐ ॐ ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ध्यानाय स्वाहा। उदानाय स्वाहा। जपानाय स्वाहा। ब्रह्मणे स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। पादौ प्रक्षालयामि। गण्डूषणं समर्पयामि। ताम्बूलं समर्पयामि। सुवर्ण।